तथा चिन्ता मास्तु। मम कार्यं पाठनं तावदेव। तत्रैव मम दृष्टिः भवति, अन्यत्र दृष्टिः न भवति। कृष्णाय वासुदेवाय हरे परमात्मने गणतज्ञाय नमो नमः। कर्माणि ततः षोडशकर्मणां निर्णयः कथ्यते सम्यक् कृष्णाचार्येण धीमता। ऋतूनां योगपद्येषु देवलः क्रममब्रवीत्। योगपद्येषु तीर्थानां तीर्थादिक्रमशो व्रजेत्। रक्षणादिकम् अनुत्तमं वा ग्रहणक्रमशोऽपि वा इति। तीर्थं ऋतुः तद्योगपद्ये प्राप्ते क्रमेण सवर्णेषु विवाहक्रमेण वदतु। पुंस्त्रियोः यदि स्यातां कारणं तत्र किं भवेत्? तत्त्वलिङ्गविभागं तु यमस्त्वाह विशेषतः। यदि संयोगकाले तु पुरुषो रागमोहितः विदां शुक्रम् अमलं तत्र जायते इति एतदुक्तम्। पुत्रः पुत्री इति यमलं तत्र जायते तस्य कारणं किम् इति पृष्टवान्। अतः यमः इति कश्चन स्मृतिकारः सः विशेषं वदति। यदा समागमं करोति पुरुषः तदानीम् अनुरागेण मोहितः सन् यदि द्विवारं वीर्यं सेचयति तदानीं तत्र पुरुषः पुत्रः पुत्री द्वयोः उत्पत्तिः भवति। अथवा द्वौ पुत्रौ जायेते अथवा पुत्रीद्वयं जायते इत्यादि एतत् सर्वम् उक्तम्। अनन्तरं पुनः उच्यते ऋतूनां योगपद्ये तु रजोदर्शनं यदि एकदैव भवति तदा देवलः क्रमं सूचयति। कश्चन पतिः वर्तते, तस्य सवर्णीयाः पत्न्यः वर्तन्ते अथवा सवर्ण असवर्णीयाः पत्न्यः बह्व्यः वर्तन्ते। कदाचित् तासां स्त्रीणां यदि एकदैव रजोदर्शनं भवति तदानीं ऋतुकाले स्त्रीणां समागमः इति वर्तते। तदानीं कस्याः स्त्रियः समागमः प्रथमतया उद्दिष्टः, प्रथमतया कस्याः स्त्रियः समागमः भवेत्? सवर्णां स्त्रियं गच्छेत् वा असवर्णां स्त्रियं गच्छेत् वा? कश्चन ब्राह्मणः वर्तते, सजातीयस्त्रियं सः स्वीकृतवान् पत्नीत्वेन, असजातीय स्त्रियम् अपि ऊढवान्। तदानीं तन्मध्ये उभयोः रजोदर्शनकालः कदाचित् एकदैव स्यात्। तदानीं किं करणीयम्? असवर्णां स्त्रियं गच्छेत् वा सवर्णां स्त्रियं गच्छेत् वा इति प्रश्नं कृतवान्। देवलः उत्तरं वदति, एकस्य ब्राह्मणस्य यदि ब्राह्मणक्षत्रियादि जातिषु समुत्पन्नाः बह्व्यः यदि पत्न्यः भवन्ति, एकदैव ऋतुकालं पश्यन्ति च ताः, तदानीं ब्राह्मणः स्वजातीयस्त्रियं गच्छेत् प्रथमतः, अनन्तरम् असवर्णस्त्रियं गच्छेत्। सर्वासु यदि समागमं करोति तदानीं पत्नीत्वेन ताः स्वीकृत्य तदानीं भोगं तेषां भोगं दत्त्वा ताः सर्वाः सुरक्षिताः भवन्ति। अर्थात् सवर्णस्त्रियं गच्छेत्, असवर्ण
स्त्री या वर्तते तामपि गच्छेत् अन्यथा किं भवति? पत्नीत्वेन कुतो वा ताः स्त्रियः अयं पुरुषः स्वीकृतवान् इति प्रश्नः भवति। अतः तत्र वञ्चनं न करणीयम् इति दृष्ट्या एवं क्रमः तत्र उक्तः इति उच्यते। अथवा एवमपि कर्तुं शक्यते इति उच्यते। या सवर्णासवर्ण
पुत्री द्वयस्यापि विवाहं कुर्वन्ति स्म। इदानीम् अस्माभिः आलोचयितुमपि न शक्यते। तादृशः कालः तदानीम् आसीत्। ब्राह्मणाः अत्यन्तं निर्धनाः आसन् तदानीम्, अतः कष्टमासीत् कालः। इदानीं तथा नास्ति। पुत्रीणाम् अभावः एव वर्तते, अतः इदानीं चिन्ता नास्ति। उत्तरत्र किं भविष्यति इति न वयं जानीमः। अतः शास्त्रे एतत् सर्वम् आलोच्य एतत् सर्वं लिखितं वर्तते। यदि एवं स्यात् तर्हि एवं करणीयम् इति तर्कः। देवसङ्कोचमाहजातः ब्राह्मण्यां द्वादशाहं स्यात् वेदोक्तं ऋतुधारणम् 10 8 षट् शेषाणां विधीयन्तेन पूर्वशः 5 दिनमारभ्य 12 आदिसङ्ख्या अवगन्तव्या इति माधवीये व्याख्यातम्। देवलः एतदपि उक्तवान्, ब्राह्मणादिजातिभेदेन ऋतुसङ्कोचः करणीयः इति वदति। यदि ब्राह्मण स्त्री काचित् वर्तते तदानीं वेदोक्त ऋतुकालः यः वर्तते स तु ऋतुकालः 12 दिनपर्यन्तम् अवतिष्ठते। एवं क्रमेण क्षत्रियस्त्रीषु 10 दिनपर्यन्तम्, वैश्यस्त्रीषु 8 दिनपर्यन्तम्, शूद्रस्त्रीषु 6 दिनपर्यन्तम् ऋतुकालः भवति इति देवलः अवोचत्। एवञ्च रजोदर्शनमारभ्य पञ्चमदिनानन्तरम् तदारभ्य ब्राह्मणस्त्री 12 दिनपर्यन्तम् ऋतुकालं प्राप्नोति। आहत्य 16 दिनानि भवन्ति। रजोदर्शनात् पञ्चमदिनादारभ्य 10 दिनपर्यन्तम्, अर्थात् आहत्य 14 दिनानि क्षत्रियस्त्रीणां ऋतुकालः। एवमेव वैश्यस्त्रीणां रजोदर्शनम् आरभ्य 12 दिनपर्यन्तम् ऋतुकालः। शूद्रस्त्री वर्तते तस्याः पुनः रजोदर्शनमारभ्य 10 दिनपर्यन्तम् ऋतुकालः। तदानीं पञ्चमदिनाद् आरभ्य 12 दिनपर्यन्तम् इति संख्याक्रमः माधवीये व्याख्यातम्। अतः एतदनुसृत्य यः कोऽपि ब्राह्मणः, पूर्वम् एवमासीत्, इदानीं तथा नास्ति। पूर्वं कश्चन ब्राह्मणः ब्राह्मणस्त्रीं स्वीकरोति स्म, अनन्तरम् अन्यजातीयस्त्रियमपि विवाहक्रमेण स्वीकरोति स्म। तदपि आसीत् पूर्वम्। अतः एतत् सर्वम् उच्यते। अनया च उक्तरीत्या हि पुरुषेण प्रयत्नतः ऋतुकालाभिगमनम् कर्तव्यम् पुत्रमिच्छत ऋतुकालाभिगमननियमम् केचिदूचिरे तदेव उच्यते। यत् अस्माभिरुक्तम् तत्क्रमेण पूर्वोक्तक्रमेण पुरुषः प्रयत्नपूर्वकम् दिनं निश्चित्य ऋतुकाले एव स्वस्त्रीं गच्छेत्। तदानीम् उत्तमां सन्ततिं सः प्राप्नोति। केचन ऋतुकालमध्ये पत्नीसमागमं करणीयमेव इति नियमम् आधृत्य तथैव कुर्वन्ति। ऋतुकाले पत्नीसमागमः भवेदेव इति नियमः वर्तते इति अभिप्रायं स्वीकृत्य केचन अन्यथा व्याख्यानं कृतवन्तः। एतादृशक्रमः वर्तते। तद्दृष्ट्या एतत् सर्वम् एवं करणीयम् इति तत्र नियमाः उक्ताः। अपुत्रस्यैव अयं नियमः कूर्मपुराणे एवमुच्यते। ऋतुकाले सपत्नीगमनं करणीयम् इति यः नियमः वर्तते, सः नियमः एतं नियमम् अनुसृत्य
यदा ऋतुकालः भवति सर्वदा तत्रैव पुरुषः रतो भवेत् इति नास्ति नियमः। यतः विवाहः किमर्थं विवाहः क्रियते इति चेत् प्रजाभिवृद्ध्यर्थम् तत्पुत्राणां प्राप्त्यर्थम् इत्येव। कामेन स्त्रीसमागमः इति शास्त्रेषु नोक्तम्। अतः यदि पुत्राः वर्तन्ते चेत् ऋतुकालः, पत्न्याः ऋतुकालः आगच्छति, भवतु नाम अवश्यं तस्याः स्त्रियः समागमः भवेदेव इति नास्ति नियमः। तथा नास्ति नियमः। यदि पुत्रः एव नास्ति तदानीं ऋतुकालस्य निरीक्षणं क्रियते। यदि पुत्राः सन्ति बहवः तथापि ऋतुकालं नातिक्रमणीयम् इति तथा नियमः नास्ति। तदेव उच्यते अपुत्रस्यैव अयं नियमः उक्तः। कूर्मपुराणे उच्यते ऋतुकालाभिगामी स्यात् यावत् पुत्रोऽभिजायते। पुत्राभावे यावत् पुत्र जननपर्यन्तम् एतादृशक्रमः ऋतुकालस्य अतिक्रमणं मास्तु इति उक्तः। ऋणापकर्षणार्थं हि पुत्रोत्पादनमिष्यते। पुत्रोत्पादनस्य आवश्यकता कुतः? पुत्रोत्पादनार्थं ऋतुकालस्य अतिक्रमणं न करणीयम् इत्युच्यते किल। पुत्रोत्पादनं कुतः? अस्माकं सुखार्थं स्त्री संयोगः क्रियते, पुत्रोत्पादनं कुतः? मास्तु इति न वक्तव्यम्। यतः यदा पुत्रस्य मुखं पिता पश्यति तदानीम् एव पितृऋणात् तस्य मुक्तिर्भवति। यद्यपि तदेव उच्यते जायमानः पुरुषः त्रिभिः ऋणवान् भवति। देवऋणं, पितृऋणं, ऋषिऋणं। देवऋणं, ऋषिऋणं, पितृऋणम् इति। अस्माकमुपरि पितृऋणं भवति। पितृऋणात् मोचनं कदा भवति? यदा पिता पुत्रस्य मुखं पश्यति तदानीं पितृऋणात् मोचनं भवति। तदर्थं पुत्रोत्पादनं करणीयम् इत्युच्यते। अतः यावत्पर्यन्तं पुत्रोत्पादनं न भवति तावत्पर्यन्तं ऋतुकालस्य अतिक्रमणं मास्तु इत्येव उक्तम्। गृहे पुनः पञ्चपुत्राः सन्ति, पञ्चपुत्र्यः वर्तन्ते, तथापि अयं ब्राह्मणः ऋतुकाले सर्वदा स्त्रीणां गमनमावश्यकम् इति वारं वारं स्त्रीसम्भोगं कर्तुं प्रयत्नं न कुर्वीत इत्युच्यते। तथा च श्रुतिः तदेव उक्तं। मया यदुक्तं तदेव अत्र लिखितम्। ओः पश्य, अहं एतद् न दृष्टवान्, तथैव उक्तवान्। तदेव वाक्यम् अत्र वर्तते। जायमानो वै ब्राह्मणः त्रिभिः ऋणवान् जायते। ब्रह्मचर्येण ऋषिभ्यः, यज्ञेन देवेभ्यः, प्रजया पितृभ्यः। येष वा अनृणो यः पुत्री यज्वा ब्रह्मचारी वासि प्रजया हि मनुष्यः पूर्णः इति वर्तते। वेदवाक्यम् एवं वदति। अस्मिन् विषये वेदः प्रमाणं भवति। वेदवाक्यं किं वदति? जायमानो वै ब्राह्मणः। यदा ब्राह्मणस्य उत्पत्तिर्भवति तदैव ब्राह्मणः त्रिभिः ऋणवान् भवति। अर्थात् तादृशस्य ऋणस्य मोचनं तेन कथमपि सम्पादनीयम्। अतः तत् जायमानः एव त्रिभिः ऋणवान् भवति। अतः गुरुकुलवासं विधाय, वेदाध्ययनं विधाय, गायत्री मन्त्रस्य उपदेशं स्वीकृत्य ऋषीणां ऋणं सः पूरयति। अर्थात् ऋषिऋणं पूरयति सः। अर्थात् ऋषिऋणात् सः मुक्तो भवति। यदा एतत् अस्माभिः वारं वारं चिन्तनीयम्। मया ऋषिऋणस्य विषये एतदुच्यते। भगवान् श्री वेदव्यासः वर्तते। तेन किं साधितम्? बहु साधितम् अस्माकं कृते।
ब्रह्मसूत्राणि लिखितानि, 18 पुराणानि लिखितानि, महाभारतं व्यरचितेन, अपि च वेदानां विभागः कृतः। तत्रापि एकैकं वेदं स्वीकृत्य तत्रापि बहुविभागाः प्रदर्शिताः सन्ति। एतत् सर्वं किमर्थम्? अपि च रामायणं वर्तते, बहुभिः ऋषिभिः बहवः ग्रन्थाः लिखिताः वर्तन्ते। एतत् सर्वं कुतः? यदि अस्माभिः न पठ्यते न पाठ्यते तदानीं ऋषिऋणात् वयं मुक्ताः न भवामः। तैः निःशुल्कम् एतत् सर्वं लिखितम्, किमपि प्रयोजनम् उद्दिश्य स्वप्रयोजनमुद्दिश्य न लिखितवन्तः, न रचितवन्तः ग्रन्थान्, अपि तु उत्तरत्र ज्ञानं भवेत्, ज्ञानप्रसारः भवेत् इति प्रधानदृष्ट्या तैः ग्रन्थाः विरचिताः सन्ति। यदि तान् ग्रन्थान् न वयं पठामः तर्हि अत्यन्तं खेदः तेषां मनसि भवति। इदानीं पश्यतु, स्मृतिमुक्तावली ग्रन्थः कृष्णाचार्येण लिखितः। कृष्णाचार्यः आलोचयति, मया च कश्चन ग्रन्थः भगवदनुग्रहेण गुरूणां राघवेन्द्रगुरूणाम् अनुग्रहेण मया अयं ग्रन्थः विरचितः। उत्तरत्र सज्जनाः भविष्यन्ति, तैः अयं ग्रन्थः स्वीक्रियते, अनन्तरं ते पठन्ति पाठयन्ति च इति कृष्णाचार्यः, स्मृतिमुक्तावलीकारः कृष्णाचार्यः तृप्तिं गच्छति। यदि यः कोऽपि पुरुषः अनन्तरकाले स्मृतिमुक्तावली इत्याख्यं ग्रन्थं न स्वीकरोति, न पठति, न पाठयति च, तदानीं कृष्णाचार्यः इदानीमपि अन्यत्र वर्तते एव, सः बहुखेदम् अनुभवति, दुःखम् अनुभवति। मया लिखितः अयं ग्रन्थः केनापि न पठितः न पाठितः, बहुश्रमं स्वीकृत्य भगवदनुग्रहेण सम्यक् अध्ययनं विधाय गुरूक्तक्रमेण मया सर्वं सम्पाद्य विरचितोऽयं ग्रन्थः, परन्तु अध्येतारः नोपलभ्यन्ते, पाठकाः न वर्तन्ते, एवं शिष्याः नैव पठन्ति इति यदा भवति तदानीं तेषाम् अतीव दुःखं भवति। तेन दुःखेन अस्माकं किं भवति? अस्माकं हानिः भवति। यतः अस्माकं दायित्वं वर्तते, ब्राह्मणानां विशेषरूपेण दायित्वं वर्तते, तेषां सर्वेषां ग्रन्थानां पठनं पाठनम् अध्ययनम् अध्यापनम् अवश्यम् अस्माभिः करणीयं भवति। यदि न क्रियते ऋषिशापः अस्माकम् उपरि आपतते। अतः अवश्यम् अस्माभिः पठनीयं भवति, पाठनीयं भवति। इदानीं मया पाठ्यते किञ्चिदिव, भवद्भिः श्रूयते। इदानीम् अस्मिन्नेव काले स्मृतिमुक्तावलीकारः कृष्णाचार्यः अत्यन्तं सन्तुष्टः भवति। आहा, यः कोऽपि कश्चन सुरेशाचार्यः वर्तते, इदानीं पाठयन्नस्ति मद्ग्रन्थम् इति महता सन्तोषेण माम् अनुगृह्णाति सः। श्रोतारः ये वर्तन्ते तानपि सः अनुगृह्णाति, यतः एतस्माद् अधिकः सन्तोषः तस्य कदापि न भवति। यतः कृष्णेन एतदेव उक्तं भगवद्गीतायां, यो मद्भक्तेष्वभिधास्यति, मद्भक्तेषु इमं ग्रन्थं यः अभिधास्यते तस्मान्मे प्रियकृत्तमः नरः अन्यः नास्ति इति स्पष्टम् उद्घोषितवान् कृष्णः। अतः यदि भगवद्गीता वर्तते, भगवद्गीतां यदि न पाठयामः
न पठामः तर्हि कृष्णः अस्मान् शपति। अतः यः पठति पाठयति अध्ययनं करोति अध्यापनं करोति तर्हि महान् सन्तोषः तस्य भवति। तस्मादुपरि सन्तोषः अन्यः तस्य नास्त्येव। तस्मात् अस्माकम् अनुग्रहः भवति, ऋषीणाम् अनुग्रहो भवति। ऋषिऋणात् वयं मुक्ताः भवामः। अतः एकं ऋणम् अस्माभिः पूरितम्, अर्थात् तस्य ऋणात् वयम् इदानीं मुक्ताः इत्यर्थः। तदेव उच्यते अत्र ऋषिऋणस्य मोचनं भवेत्। यज्ञादीन् विदाय पूजादीन् विदाय देवतानां ऋणं देवताऋणात् देवऋणात् मुक्ताः भवामः। अनन्तरम् उत्तमपुत्रं प्राप्य पुत्रीं वा प्राप्य पितृऋणात् अस्माकं मोचनं भवति। अतः ऋषयः इह अमुत्र च सुखकारणं किं वेदः। अतः वेदे यदुक्तं तत्स्वीकृत्य शास्त्राणि विरचितवन्तः। अतः ऋषीणां यदृणं वर्तते अस्माकम् उपरि तस्य प्रत्यर्पणं करणीयम्। अतः तदर्थम् अध्ययनं विधेयम्। तदानीं ऋषिऋणात् वयं मुक्ताः भवामः इत्युच्यते। तद्वदेव देवाः किं कुर्वन्ति? वृष्टिं विधाय अस्माकं जीवनस्य यद्यदावश्यकं वर्तते तत्सर्वं पूरयन्ति देवाः। अस्माकं देहेषु इन्द्रियाभिमानित्वेन तत्त्वाभिमानित्वेन देवानां स्थितिः वर्तते। अतः अस्माकं देहे बहूनां देवानां स्थितिर्वर्तते। देवताः बह्व्यः अत्र वर्तन्ते। ते किं कुर्वन्ति? इन्द्रियाणि सम्प्रेर्य अस्माकं ज्ञानं जनयन्ति। के? देवाः। अतः अस्माकं तत्त्वज्ञानस्य सम्पादनार्थं देवाः पूर्णरूपेण कारणं भवन्ति। अतः तथा वक्तुं शक्यते। देवाः एव अत्र कारणम्। गुरुषु स्थित्वा देवाः अस्माकं तत्त्वज्ञानं प्रयच्छन्ति। यागाः भवन्ति, एवं पूजाः भवन्ति। तया पूजया तेन यागेन च तृप्ताः देवाः अस्मान् अनुगृह्णन्ति। तदानीम् अस्माकं देवऋणात् मुक्तिः उपलभ्यते। तथैव अस्माकं पिता वर्तते, पितामहः प्रपितामहः वर्तते, माता भवति, मातामही भवति, पितामही भवति, प्रपितामही भवति। एवं क्रमेण मातृपक्षे पितृपक्षे मातृपक्षेऽपि माता भवति, मातामहः मातृपितामहः। एवं क्रमेण साक्षात् परम्परया वा अस्माकं देहस्य उत्पादने सर्वे जनाः कारणानि भवन्ति। अतः अस्माभिः यदि सत्पुत्रः अस्माभिः प्राप्यते तदानीं तेषां यदृणम् अस्माकम् उपरि भाति, तेषां ऋणं यदस्माकम् उपरि वर्तते तस्मात् ऋणात् अस्माकं मुक्तिर्भवति। अतः अवश्यम् अस्माभिः पुत्रादीनां सम्पादनं करणीयम् इत्युच्यते। एवञ्च ब्रह्मचारी भवति। ब्रह्मचर्यस्य स्वीकरणेन ऋषिऋणस्य
ಯಜ್ಞೇನ ದೇವಋಣಸ್ಯ ಸತ್ಸಂತಾನೇನ ಚ ಪಿತೃಋಣಸ್ಯ ಚ ಮೋಚನಂ ಭವತಿ. ಉತ್ತಮಪುತ್ರಾಣಾಂ ಸಂಪಾದನೇನ ಅಸ್ಮಾಕಂ ಯೇ ಪಿತರಃ ವರ್ತಂತೆ, ಪಿತಾ ಭವತಿ, ಪಿತಾಮಹಃ ಭವತಿ, ಮಾತಾ ಭವತಿ, ಮಾತಾಮಹಃ ಭವತಿ, ಅಥವಾ ಏವಂ अस्माकं प्राक्तनाः ये भवन्ति ते जीवितकाले अत्यन्तं सुखम् अनुभवन्ति. शिशूनां पालनेन पोषणेन शिशुभिः साकं क्रीडनेन च ते पुनः अस्माकं प्राक्तनाः पुनः जीवितकाले शिशुभिः साकं क्रीडनेन च महत् सन्तोषम् अनुभवन्ति. एवञ्च तदानीं तेषां सन्तोषः जायते. अनन्तरं ते किं कुर्वन्ति? मत्पुत्रेण कश्चन पुत्रः समुत्पन्नः, मत्पुत्रः पुत्रं सम्पादितवान् अस्ति. तेन साकम् अहं बहु सन्तोषम् अनुभूतवान् इति विभाव्य ते अस्मान् आशीर्वचोभिः अनुगृह्णन्ति इत्युच्यते. अतः ते किं कुर्वन्ति? मोक्षसाधनम् इति यद्वर्तते तत्सम्पादने यदा वयं प्रवृत्तिं कुर्मः तदानीं ते अदृश्यरूपेण स्थित्वा ते अस्माकं पूर्वजाः पितरः अस्माकं साधनानुष्ठानस्य साहाय्यं विधास्यन्ति. एतद् न ज्ञातं सर्वेभ्यः. एवं कुर्वन्ति. मुक्तिं प्रति यत् साधनम् अनुष्ठेयं वर्तते अस्माभिः ज्ञानसम्पादनं, तस्यां दिशि ते पितरः अस्मान् अनुगृह्णन्ति. अतः पुत्राणां प्रापणं वरम्. अनन्तरं ते पुनः मरणानन्तरं यदा अस्माभिः श्राद्धं क्रियते, तीर्थयात्रा क्रियते, अन्नदानं क्रियते, तदानीं ते किं कुर्वन्ति? अस्माकं प्रति पुण्यं प्रयच्छन्ति. उत्तमलोकप्राप्त्यर्थं ते एव अस्माकं ते कारणानि भवन्ति. अतः यः पुत्रवान् भवति, एक एव पुत्रः स्यात्, सः पितॄणात् मुक्तो भवति. तथा देवान् उद्दिश्य यः यागं करोति, पूजां करोति, सः देवऋणात् मुक्तो भवति. ब्रह्मचर्यानुष्ठानात् अनन्तरं वेदानां शास्त्राणाम् आगमानां च अध्ययनम् अध्यापनं विधाय कश्चित् पुरुषः ऋषिऋणात् मुक्तो भवति. एवञ्च त्रिभिः अर्थात् त्रिभ्यः ऋणेभ्यः मुक्तो भवति यः, सः लोके पूजां च गृह्णाति, पूज्यो भवति. अतः सत्सन्तानार्थं सत्पुत्रप्राप्त्यर्थं मनुष्यस्य प्रयत्नः अत्यन्तम् आवश्यकः. तदुद्दिश्य एतत् सर्वम् अस्माभिः कथितम्. तदैव अयं मनुष्यः पूर्णो भवति यदा पुत्रवान् भवति इत्युच्यते. तावत्पर्यन्तं स तु अपूर्णः एव इति वेदः वदति. तथा च श्रुतिः जायमानो वै ब्रह्मणः त्रिभिर्ऋणवान् जायते ब्रह्मचर्येण ऋषिभ्यः यज्ञेन देवेभ्यः प्रजया पितृभ्यः एष वा अनृणो यः पुत्री भवति यज्वा ब्रह्मचारी वा असि
प्रजया हि मनुष्यः पूर्णः इति उक्तम्। अन्यथा अस्माकम् अपूर्णता भवति इत्युच्यते। अनन्तरम् मन्त्रवर्णोऽपि एवमेव वदति। ऋणमस्मिन् सन्नमयति अमृतत्वम् च गच्छति पिता पुत्रस्य जातस्य पश्येत् चेत् जीवतो मुखम् इति उच्यते। पुरुषः ब्रह्मचर्येण ऋषिऋणात् मुक्तो भवति। गृहस्थो भूत्वा यज्ञयागादिभिः देवऋणात् मुक्तो भवति। एकमेव सत्पुत्रं प्राप्य सः आयुष्मान् भवति। यदा स्वपुत्रस्य मुखं पश्यति तदा पितृऋणात् सः मुक्तो भवति। एवं यः औरसपुत्रः वर्तते तन्मुखं वीक्ष्य मोक्षमपि सः प्राप्नोति इत्युच्यते। एतदेव मन्त्रवर्णस्य विवरणम् एवं वर्तते। श्लोकरूपेण अयं मन्त्रः अत्र प्रतिपादितः। वेदे एतत् सर्वम् उक्तम्, तत्सर्वं संक्षिप्य अत्र वेदमन्त्राणाम् अभिप्रायं स्वीकृत्य अत्र लिखितमस्ति। अतः अस्य नामधेयं किम्? मन्त्रवर्णः इति। मन्त्रवर्णो नाम कः इति चेत् किम् अयं वेदो वा? नैव। वेदे यदुक्तं तदभिप्रायं स्वीकृत्य यत्र विषयाणां संक्षेपरूपेण विवरणं क्रियते सः भागः मन्त्रवर्णभागः इत्युच्यते। नेयं श्रुतिः, परन्तु श्रुत्यभिप्रायं लिखितम्, अतः अयं मन्त्रवर्णः इत्युच्यते। ऋणमस्मिन् सन्नमयत्